कामरूपसमुद्भूते कामपीठावतंसके विश्वाधारे महामाये कामेश्वरी नमोस्तुते। अव्यक्त विग्रहे शान्ते सन्तते कामरूपिणी कालगम्ये परे शान्ते कामेश्वरी नमोस्तुते। या सुषुम्नान्तर आलस्था चिन्त्यते ज्योतिरूपिणी प्रणतोऽस्मि परं धीरं कामेश्वरी नमोस्तुते। दंष्ट्राकरालवदने मुण्डमालोपशोभिते सर्वतः सर्वगे देवी कामेश्वरी नमोस्तुते। चामुण्डे च महाकाली काली कपोलहारिणी पाशहस्ते दण्डहस्ते कामेश्वरी नमोस्तुते। चामुण्डे कुलमालास्ये।